नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा मेल्पत्तूर नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् प्रह्लादचरितमिति त्रयोविंशतितम दशकात् समुद्धृतः पञ्चमः श्लोकः अहमत्र पठामि। सुरारीणां हास्यं तव चरणदास्यं निजसुदे सदृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुं गुरुप्रोक्तं चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे। अथ श्लोकस्य पदच्छेदः सुरारीणां हास्यं तव चरणदास्यं निजसुदे सः दृष्ट्वा दुष्टात्मा गुरुभिः अशिशिक्षत् चिरम् अमुं गुरुप्रोक्तं च असौ इदम् अभद्राय दृढम् इति अपाकुर्वन् सर्वं तव चरणभक्त्या एव ववृधे। अनन्तरम् अन्वयः सुरारीणां हास्यं तव चरणदास्यं निजसुदे दृष्ट्वा सः दुष्टात्मा गुरुभिः अमुं चिरम् अशिशिक्षत् गुरुप्रोक्तं च असौ इदम् अभद्राय दृढमिति सर्वम् अपाकुर्वन् तव चरणभक्त्या एव ववृधे। अन्ते श्लोकस्य सारांशश्च असुरैः परिहास्यमाना भवत्पादभक्तिः स्वपुत्रे प्रह्लादे प्रत्यक्षतया दर्शनात् दुष्टात्मा सः हिरण्यकशिपुः चिरकालं गुरूणाम् अधः शिक्षाम् अभ्यासयामास। तैः गुरुभिः पठिताः सर्वाः अमङ्गलकराः इति निश्चयन् सः प्रह्लादः भवतः उत्तमभक्तरूपेण वृद्धिं प्राप्नोति स्म। धन्यवादः।